शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। निधाय हृदविश्वेशं विधाय गुरुवन्दनं बालानां सुखबोधाय क्रियते तर्कसङ्ग्रहः विश्वेश्वरं साम्भूर्तं प्रणिपत्य गिरां गुरुं टीकां शिशुतां कुर्वे तर्कसङ्ग्रहदीपिकाम्। परार्थानुमानमाह यत्विधीयत् स्वयमेव धूमा अग्निमनुमाय परप्रतिपत्त्यर्थं पञ्चाव्यवाक्यं प्रयुङ्क्ते तत्परार्थानुमानम्। यच्छब्दस्य तत्परार्थानुमानम् इति तच्छब्देन सह अन्वयः यत् तत् भवतु। पञ्चावयववाक्यम् इत्युक्तं तत्र उदाहरति यथेति अन्वयस्वरूपमाह यथा पर्वतो वह्निमान् इत्यादिकं यदस्ति तत् एकम् उदाहरणमेव अत्र उच्यते, न तु तस्य लक्षणमपि। नाम प्रतिज्ञायाः लक्षणं नोक्तं। पर्वतो वह्निमान् इति एकविधप्रतिज्ञा नाम उदाहरणतया प्रदर्शयति। उदाहृतवाक्येषु प्रतिज्ञादिविभागमाः पर्वतो वह्निमान् इति अत्र लक्षणान्युच्यन्ते। साध्यवत्ता पक्षवर्ता पक्षवचनं प्रतिज्ञा, साध्यवत्तया पक्षवचनं प्रतिज्ञा नाम पक्षतावच्छेदकावच्छिन्न विशेष्यता निरूपित साध्यतावच्छेदकावच्छिन्न प्रकारताशाली शाब्दबोध जनकवाक्यम् इत्यर्थः। वचनम् इत्युक्तम्। अनन्तरं पञ्चम्यन्त लिङ्गप्रतिपादकं वचनं हेतुः। पञ्चम्यन्तं यत् धूमात् इति, तर्हि पञ्चम्यन्तं यत् तत्र लिङ्गप्रतिपादकं नाम हेतुतावच्छेदकावच्छिन्न विषयताशाली शाब्दबोधजनकं वाक्यम् इति उच्यते। व्याप्तिप्रतिपादकं प्रतिपादकम् इति अस्ति। प्रतिपादकं नाम किं? प्रतिपत्तिजनकम् इत्यर्थः प्रतिपादकम् इत्यस्य। प्रतिपत्तिश्च प्रकृते शाब्दबोधः अभिप्रेतः। यतः वाक्यं खलु उच्यते अतः वाक्येन जायमानः बोधः शाब्दबोध एव भवति। हेतुसाध्यवत्तया पक्षप्रतिपादकं वचनं निगमनं। हेतुसाध्यवत्तया नाम यत्र यत्र धूमस्तत्र अग्निः इत्यत्र किमुच्यते? हेतुवत्वं साध्यवत्वं च पक्षभिन्ने ज्ञायते। पक्षप्रतिपादकं वचनं किं व्याप्तिप्रतिपादकं वचनम् उदाहरणं, क्षम्यतां, व्याप्तिप्रतिपादकं वचनम् उदाहरणं। तत्र व्याप्तिः खलु, यत्र यत्र धूमः तत्र अग्निः इत्युक्तौ तत्र तेन व्याप्तिरवगम्यते। अतः तत्र व्याप्तिविषयकशाब्दबोधजनकं वाक्यं। व्याप्तिविशिष्टलिङ्गप्रतिपादकं तथा चायं नाम वह्निव्याप्य धूमवान् पर्वतः इति तथा चायम् इत्यस्य अर्थः। अतः तत्र किं ज्ञायते? व्याप्तिविशिष्टलिङ्गप्रतिपादकं, लिङ्गं नाम हेतुः, हेतुविषयकं शाब्दबोधो जायते। हेतुसाध्यवत्तया पक्षप्रतिपादकं तस्मात् तथा, तस्मादित्यत्र तच्छब्देन किं स्वीक्रियते? हेतुः स्वीक्रियते। तथा च हेतुज्ञानज्ञाप्य साध्यवान् पर्वतः इति हेतु निगमनवाक्यात् जायमानः बोधः। तर्हि प्रत्येकमपि एकैकस्यापि अवयववाक्यस्य किं प्रयोजनं नाम तस्य मुख्यं प्रयोजनं किम् इति चेत् पक्षज्ञानं प्रतिज्ञाप्रयोजनं। प्रतिज्ञया किं ज्ञायते? पक्षः कः इति ज्ञायते। विशिष्य लिङ्गज्ञानं हेतुप्रयोजनं। लिङ्गं नाम हेतुः। हेतुवाक्यात् हेतुः नाम कः? हेतुतावच्छेदकविशिष्टतया हेतोर्ज्ञानं। व्याप्तिज्ञानम् उदाहरणप्रयोजनं। यतः इदानीं भवतु व्याप्तिज्ञानम् उदाहरणप्रयोजनम्। असाधारणतया उदाहरणवाक्येन किं ज्ञायते? व्याप्तिर्ज्ञायते। पक्षधर्मताज्ञानम् उपनयप्रयोजनं। पक्षधर्मताज्ञानं नाम लिङ्ग हेतुवत्वं पक्षे। अबाधितत्वादिज्ञानं निगमनप्रयोजनम्। अबाधितत्वादिकम् इत्यनेन हेतौ तत्र हेत्वाभासराहित्यम्। अबाधितत्वं नाम किं? बाधरूपहेत्वाभासरहितत्वम्। अबाधितत्वम्, असत्प्रतिपक्षितत्वम्, अव्यभिचरितत्वम् इत्यादिकं तत्र केचन हेतौ सद्धेतौ विद्यमानाः
धर्माः के ते पञ्चहेत्वाभासराहित्यम् इति स्वीक्रियताम्। पञ्चापि ये हेत्वाभासाः सन्ति तदभावज्ञानं तदवश्यम् अपेक्षते। तत् निगमनवाक्यात् अवगम्यते। यदि कुत्रचित् व्याप्तिस्थले वा पक्षधर्मताज्ञाने वा लिंग किं पक्षधर्मताज्ञाने ज्ञानेन वा यत्र क्वापि यदि क्लेशः यदि स्यात्, नाम यः कश्चित् यदि हेत्वाभासः तत्र स्यात्, तर्हि निगमनवाक्यं वा व्याप्तिवाक्यं वा निगमनवाक्यं न उपनयवाक्यं वा उदाहरणवाक्यं वा नैव सम्भवति। व्याप्तौ क्लेशाः सन्ति चेत् उदाहरणवाक्यं न सम्भवति, पक्षधर्मतायां क्लेशः अस्ति चेत् उपनयवाक्यं न सम्भवति। एवमेव मुख्यतया इदं द्वयं। तर्हि यदि इदं द्वयमपि अवतीर्य अग्रे आगतं चेत् तर्हि तत्र दोषाः न सन्ति इति, हेतौ दोषाः न सन्ति इति तत्र अभिप्रायः इति स्वीकृत्य अबाधितत्वादिकं निगमनप्रयोजनं निगमनेन किमवगम्यते इत्युक्तौ न साध्यवत्वं न हेतुमत्वं। किमर्थं तत्सर्वं पूर्वं ज्ञातमेव। किमर्थं पक्षज्ञानं प्रतिज्ञाप्रयोजनम् इत्युक्तं तत्र तु किं पक्षे साध्यवत्ता ज्ञानं जायते, अतः तत्र पक्षसाध्यज्ञानं जातं। लिंगे नाम हेतुवाक्येन हेतुज्ञानं जातं, व्याप्तिज्ञानं जातं, पक्षधर्मताज्ञानं जातम्। अन्यत् किमपि नूतनतया निगमनवाक्येन जायते इत्युक्तौ तत् किम् इत्युक्तौ प्रकृतहेतौ हेत्वाभासराहित्यज्ञानं, तदेव अबाधितत्वादिकम् इति उच्यते। अबाधितत्वादिकं निगमनप्रयोजनम् इति प्रत्येकमपि अवयवस्य लक्षणम् एवं तस्य प्रयोजनं च अत्र उपपादितम्। स्वार्थानुविदुरार्थानुमित्योः लिंगपरामर्श एव कारणं तस्मात् लिंगपरामर्शोऽनुमानम्। इदानीम् अत्र आशंका, लिंगपरामर्शः नाम किम् इत्युक्तौ व्याप्तिविशिष्टहेतुमत्ताज्ञानम् इति उक्तम्। तर्हि किं वह्निव्याप्य धूमवान् पर्वतः इति ज्ञानम्। आदौ यदि पश्यामः तत्र पर्वते धूमदर्शनं, तदुत्तरं व्याप्तिस्मरणं, तदुत्तरं परामर्शः, तदुत्तरम् अनुमतिः इति उच्यते, उपपाद्यते। तर्हि वस्तुगत्या परामर्शे विशिष्यतया किं भाति? यतः यत् पर्वते धूमदर्शनमस्ति तत् किम् उच्यते? पक्षधर्मताज्ञानं भवति। तर्हि तत्र पक्षधर्मत्वं ज्ञातं। व्याप्तिज्ञाने व्याप्तिः विषयः, तर्हि व्याप्तिः ज्ञातः, पक्षधर्मता च ज्ञातः। पुनः विशिष्य वस्तुगत्या परामर्शे अपूर्वविषयः किमपि न ज्ञायते, परं यद्व्याप्तिविशिष्टं तदेव पक्षधर्मोऽपि स एव पक्षधर्मोऽपि पक्षेऽपि वर्तते। यद्व्याप्तिविशिष्टं तदेव पक्षेऽपि वर्तते इति उभयमपि एकत्र ज्ञाने विषयः भवति। पूर्वं यत् ज्ञानद्वये विषयकलिततया भातं व्याप्तिः एवं पक्षधर्मता च, तद्वयमपि परामर्शे एकस्मिन्नेव युगपत् ज्ञायते, एकस्मिन्नेव ज्ञायते। यतः धूमवान् पर्वतः इति प्रथमं ज्ञानं, धूमः वह्निव्याप्यः इति द्वितीयं ज्ञानं, तृतीयं ज्ञानं किमस्ति? इदं द्वयं मिलित्वा वह्निव्याप्य धूमवान् पर्वतः इत्येव ज्ञायते। अत एव इदं विशिष्टपरामर्शः इत्यपि उच्यते। तर्हि इदानीम् आशंका, विशिष्टपरामर्शस्य अपेक्षा किमस्ति? ननु व्याप्तिस्मृति पक्षधर्मताज्ञानाभ्यामेव। व्याप्तिस्मृतिः नाम किं? यत्र धूमस्तत्राग्निः इति व्याप्तिस्मरणं यज्जातं तत् केन ज्ञायते? पक्षधर्मताज्ञानेन सा स्मृतिर्जायते। तर्हि व्याप्तिस्मृतिपक्षधर्मताज्ञानाभ्याम् एव अनुमितिसम्भवे। अनुमितो किमपेक्षते? व्याप्तिज्ञानमपेक्षते, पक्षधर्मताज्ञानमपेक्षते। तद्वयं तु विषकलितज्ञानाभ्यामेव सम्भवति। पुनः विशिष्टपरामर्शः इत्यस्य अपेक्षा का? अतः धूमवान् पर्वतः धूमः वह्निव्याप्यः इति ज्ञानद्वयादेव पर्वतो वह्निमान् इत्यनुमिति सम्भवे। पुनः विशिष्टपरामर्शः किमर्थम् अङ्गीकर्तव्यम्? अत्र क्रमः कथमुच्यते इत्युक्तौ नैयायिकैः धूमवान् पर्वतः वह्निव्याप्य धूमवान् पर्वतः, क्षम्यतां, धूमवान् पर्वतः इति पक्षधर्मताज्ञानं, तेन यत्र धूमस्तत्राग्निः तथा महानसः इति व्याप्तिज्ञानं, तदुत्तरं विशिष्टपरामर्शः वह्निव्याप्य धूमवान् पर्वतः इति तदुत्तरं पर्वतो वह्निमान् इत्यनुमितिः इति उच्यते। अत्र वह्निव्याप्य धूमवान् पर्वतः इति विशिष्टपरामर्शः किमर्थम् अङ्गीकार्यः?
धूमवान् पर्वतः वह्निव्याप्य किं धूमवान् पर्वतः धूमः वह्निव्याप्यः इति ज्ञानाभ्यामेव सम्भवति खलु। अनुमितौ तु इदं द्वयमेव अपेक्षते। अनुमितौ पक्षधर्मताज्ञानम् अपेक्षते, व्याप्तिज्ञानम् अपेक्षते, किन्तु इदं द्वयम् एकस्मिन्नेव ज्ञाने विषयः भवेत् इति तु नियमः नास्ति तत्र। पक्षधर्मता व्याप्तिज्ञानश्च एकस्मिन्नेव ज्ञाने विषयः भवति चेदेव अनुत्तिर्भवति इति नियमः नास्ति। अतः किमर्थम् एवं रीत्या कल्प्यते इति चेत् उच्यते सत्यं नाम यत्र पूर्वम् उदाहरणम् उक्तं किं तर्कसङ्ग्रहे मूले यदुक्तं किं पर्वते धूमं पश्यन् व्याप्तिं स्मरति इत्यादिकं यद् अस्ति, तादृशस्थलेषु प्रायः इदं भाति यत् पक्षधर्मता किं परामर्शस्य अपेक्षा न स्यादिति, किन्तु शाब्दपरामर्शः इति कश्चित् परामर्शः वह्निव्याप्य धूमवान्। शाब्दपरामर्शः नाम किं? शब्दात् जायमानः परामर्शः नाम किं? तत्र इदं वास्तविकतया धूमं दृष्ट्वा व्याप्तिं स्मरति इत्यादिकं नास्ति, किन्तु वह्निव्याप्य धूमवान् पर्वतः इति वाक्यम् उच्चारितं अथवा वाक्यम् उच्चारितं, तेन जातः यः शाब्दबोधः अस्ति सः यः परामर्शः अस्ति, तस्मात् यत्र अनुमितिरुत्पन्ना तत्र तावत् एतादृशविशिष्टपरामर्शस्य कारणत्वं तु अङ्गीकर्तव्यमेव। यत्र केवलं शब्दादेव वह्निव्याप्य धूमवानयं पर्वतः इति वाक्यादेव वह्निव्याप्य धूमवानयं पर्वतः इति ज्ञानं जातं शाब्दबोधात्मकं, तदुत्तरं पर्वतो वह्निमान् इति यत्र अनुमितिर्जाता, तादृशस्थले तु व्याप्तिज्ञानम् अथवा पक्षधर्मताज्ञानं विषयकलिततया ततः प्राग् नास्ति। किमर्थम्? इदं स्वाभाविकतया न जातम्, इदं शब्दादेव जातम्। अतः तस्य आधारः कः इत्युक्तौ परामर्शस्य आधारः परामर्शबोधकं वाक्यमेव तत्र आधारः, कारणम् आधारः नाम। तर्हि तादृशस्थले तु अनुमितिं प्रति शाब्दपरामर्शस्य कारणत्वं तु अङ्गीकर्तव्यमेव। शाब्दपरामर्शादेव नाम शब्दात् जातस्य परामर्शात्मकस्य ज्ञानस्यैव तत्र कारणत्वम् अङ्गीकर्तव्यं। तर्हि तत्र चेत् विशिष्टपरामर्शः कारणं, तदितरस्थलेषु चेत् व्याप्तिज्ञानम् एवं पक्षधर्मताज्ञानमिति ज्ञानद्वयं कारणम् इति बहुविधानि कारणानि अनुमितौ कल्पनीयानि भवेयुः। अतः किं क्रियते इत्युक्तौ तदपेक्षया लाघवात् सर्वत्र एकमेव कारणं। यतः यदि व्याप्तिस्मरण पक्षधर्मताज्ञानयोः कारणत्वं कल्पनीयं चेत् तर्हि तत्र किं भवति? व्यक्तिद्वयस्य कारणत्वं कल्पनीयम्, अनुमितिकारणत्वम्। अत्र चेत् एकस्यैव परामर्शव्यक्तेः कारणत्वम् इति लाघवमस्ति। अतः लाघवानुरोधेन सर्वत्रापि परामर्शस्यैव विशिष्टपरामर्शस्यैव कारणत्वं भवतु इति उच्यते। वह्निव्याप्य धूमवानयम् इति शाब्दपरामर्शस्थले परामर्शस्य आवश्यकतया लाघवेन सर्वत्र परामर्शस्यैव कारणत्वात्, अतः लाघवानुरोधेन सर्वत्र परामर्शः एव कारणं भवतु इति जातम्। तर्हि लिङ्गज्ञानम् इति एकमुक्तं तदुत्तरं, तस्मात् लिङ्गपरामर्शोऽनुमानम् इति। लिङ्गपरामर्शः नाम किं? लिङ्गविषयकः परामर्शः ज्ञानम् इति। लिङ्गं कारणं वा, ज्ञायमानं लिङ्गं कारणं वा, लिङ्गविषयकं ज्ञानं कारणं वा इति पक्षद्वयं भवति। नाम हेतुज्ञानं कारणं वा, ज्ञेयं यः ज्ञाने विषयीभूतहेतुः कारणं वा इति। प्राचीनानां मते लिङ्गमेव कारणं, लिङ्गमेव करणम् अथवा करणं लिङ्गं करणं चेत् कः क्लेशः इत्युक्तौ अतीत अनागतादौ व्यभिचारात्। नाम ज्ञायमानं लिङ्गं नाम स्वरूपतः लिङ्गं हेतुः धूमः एव अनुमितौ कारणम् इति यद्युच्यते, तर्हि इदानीं धूमः अस्ति चेत् सम्भवति यत् भवतु धूमम् एव प्रकृते, धूमः एव प्रकृते अनुमितिं प्रति कारणम् इति उपपादयितुं शक्येत। किन्तु यत्र धूमः नष्टः, पूर्वं कदाचित् धूमः दृष्टः, इदानीं सर्वं तदेव खलु। इदानीं तर्कसङ्ग्रहे यदा उच्यते तदा अस्माकं पुरतः धूमः किमपि नास्ति। अत्र उच्यते इति कृत्वा अस्माभिः ऊहा क्रियते, एवं स्यात् चेत् एवं स्यात् इत्येवं रूपेण। तर्हि सः धूमः यः अस्ति सः प्राक्कालीनः धूमः स्यात्, कदाचित् अनागतः नाम भविष्यत्कालीनः धूमः स्यात्। अतीतः अनागतः, अतीतः नाम भूतकाले विद्यमानः, अनागतः नाम भविष्यत्काले विद्यमानः। तर्हि प्राक्काले भूतकाले वा भविष्यत्काले वा विद्यमानः धूमः
इदानीं नास्ति तर्हि सः धूमः इदानीं नास्ति चेत् इदानीं तु अनुमितिरुत्पद्यते अनुमितिः यदा उत्पद्यते तदा तु धूमः नास्ति यदि हेतुः एव कारणं स्यात् न तु हेतुज्ञानं तर्हि अयं क्लेशः यदि हेतुज्ञानम् इत्युच्यते तर्हि ज्ञानं खलु उच्यते ज्ञानं स्मरणात्मकं भवेत् ज्ञानं प्रत्यक्षात्मकं भवेत् यदि धूमः अस्ति चेत् लिङ्गज्ञानं हेतुज्ञानं यदस्ति धूमज्ञानं तत् प्रत्यक्षात्मकं भवेत् यदि नास्ति तर्हि किं भवति स्मरणं भवेत् कदाचित् शाब्दबोधात् भवेत् शाब्दबोधरूपा भवेत् एवं रूपेण तत्र सम्भवति अतः तत्र हेतुज्ञानम् अतीत अनागतादौ व्यभिचारात् व्यभिचारात् नाम किम् अतीत अनागत धूमस्य अभावेपि अनुमितिरूपकार्योत्पत्त्या कारणाभावेपि कार्योत्पत्त्या किं व्यतिरेक व्यभिचारः कार्यकारणभावे व्यभिचारः उच्यन्ते प्रागपि आगतमिति मन्ये इदं तर्हि तादृश व्यतिरेक व्यभिचारवशात् प्रकृते लिङ्गविषयकं ज्ञानम् इति उच्यते व्यापारवत् करणं कारणं कारणं करणम् इति मते परामर्शद्वारा व्याप्तज्ञानं तदेव उच्यते इदानीं करणत्वं नाम किम् इदानीं करणं नाम किं व्यापारवदसाधारणं कारणं करणम् इति उच्यते यदि व्यापारवदसाधारणं कारणम् इत्युच्यते तदा परामर्शस्य कारणत्वं न सम्भवति किमर्थं परामर्शः यद्यपि अनुमितिं प्रति असाधारणं कारणं किन्तु व्यापारवान् न परामर्शः किमर्थं व्यापारः परामर्शः एव व्यापारः यतः तज्जन्यत्वे तज्जन्यजनकत्वं व्यापारत्वं तर्हि व्याप्तिज्ञानजन्यत्वे तु व्याप्तिज्ञानजन्य अनुमितिजनकत्वं परामर्शे अस्ति न तु परामर्शजन्यत्वे सति परामर्शजन्यजनकत्वम् अन्यस्य कस्यचित् इति कृत्वा व्यापारवत्वं यद्यपि परामर्शे अस्ति व्यापारवत्वं परामर्शे नास्ति इत्यतः तस्मिन् मते तज्जन्यत्वे सति तज्जनकत्वं व्यापारत्वं तद्वत्वे सति असाधारणकारणत्वं यदि करणत्वम् इत्युच्यते तर्हि व्याप्तिज्ञानं करणं भवति तर्हि व्याप्तिज्ञानं तु व्यापारवान् परामर्शरूप व्यापारवान् असाधारणकारणं च तर्हि परामर्शद्वारा व्याप्तिज्ञानम् अनुमितिं जनयति इत्यतः व्याप्तिज्ञानं तत्र करणं भवति तज्जन्यत्वे तज्जनजनको व्यापारः अनुमानं संहरति तस्मादिति तर्हि स्माल्लिङ्गपरामर्शो अनुमानं भवति।